सर्वेषु विषयेषु शास्त्रे पुस्तकप्रकाशने बाल्ये एव वयसि बहूनि पुस्तकानि एते प्रकाशितवन्तः। अर्थसङ्ग्रहस्य व्याख्या, पाठदीपिकायाः व्याख्या, एवं रीत्या बहूनि पुस्तकानि, एवं बह्व्यः सङ्गोष्ठयः, एवं कार्यशालाः सर्वत्रापि गतं। शङ्करमठे, काञ्चीपुरे शङ्करमठे विद्वत्सभा प्रचलति चेत् तत्र एते प्रधानवक्तारः भवन्ति। एवं रीत्या गत्वा एवं बहूनि आर्टिकल्स् नाम बहवः लेखाः एतैः प्रकाशिताः। शिक्षाशास्त्रविभागे विद्यावारिधिं समाप्तवन्तः प्रथमम्, अनन्तरं मीमांसाविभागेपि विद्यावारिधिद्वयं प्राप्तम् एतैः। अस्माभिः चिन्तितम् अत्रैव उद्योगः प्राप्यते, अस्माकं सहकारः एतैः प्राप्यते इति चिन्तितं। भगवत्कृपा तु अन्या, गङ्गातीरे एव तत्र स्थातव्यम् इति, अतः तत्र गतवन्तः। एतादृशाः अत्र समागताः भवन्ति। अन्योपि विषयः, एतैः प्राजेक्ट् स्वीकृतं, प्रायोगिकं। किमिदम् इति चेत् न्यायप्रकाशे एव प्राजेक्ट्, अतः पाठने इतोपि वैशिष्ट्यं भवति। तत्र पवर् पायिण्ट् रूपेणैव एते पाठयन्ति। एतेभ्यः विश्वविद्यालयपक्षतः कार्यशालापक्षतश्च स्वागतं व्याकुर्मः। कृपया आगच्छन्तु, पाठयन्तु। अपेक्षते। श्रीगुरुभ्यो नमः। सर्वादौ अयम् अवकाशः नारायण आचार्यैः दत्तः इत्यतः तेभ्यः धन्यवादाः। वयं सर्वे शिष्टाः वा न वा? शिष्टाः। तर्हि किं कर्तव्यम्? आदौ मङ्गलाचरणं कुर्मः। मङ्गलश्लोकाः कण्ठस्थीकृताः वा? एकवारम् उच्यताम्। पुरुषार्थचतुष्टयं प्राप्यते तमहं वन्दे गोविन्दं भक्तवत्सलम् अनन्तगुणसम्पन्नम् अनन्तभजनप्रियम् अनन्तरूपिणं वन्दे गुरुमानन्दरूपिणम्। यत्पर्यन्तं जातम्? इयं कार्यशाला भवति खलु? तर्हि कार्यशालायां किं भवति? नाम्न्येव अस्ति उत्तरं, कार्यशाला। तर्हि कार्यं स्यात्। कार्यं विना कार्यशाला भवति वा? तर्हि एकं कार्यं वदामि, एतावत्पर्यन्तं किं जातं तद्विषये एकैकं पीपीटी कुर्वन्तु। यदि कम्प्यूटर् नास्ति, लैपटॉप नास्ति, तर्हि लैब अस्ति खलु, लैब मध्ये गत्वा कर्तुं शक्यते। एकस्मिन् विषये पीपीटी। परश्वः पश्यामः। 5 स्लैड् वा 10 स्लैड् वा? अनन्तरं विभागस्य कृतेपि अपेक्षते, न्याक् इत्यादि यदा भवति तदा प्रदर्शयितुं शक्यते। भवतां नाम्न्येव प्रदर्शयामः। प्रकरणविषये चलति खलु? प्रकरणं नाम किम् उक्तम्? नेक्स्ट्। प्रकरणविषये किम् उक्तम्? उभयाकाङ्क्षा खलु? नाम आकाङ्क्षा द्वयं भवति चेत् तत् प्रकरणम् इति। आकाङ्क्षा द्वयं, कुत्र कुत्र आकाङ्क्षा? अङ्गस्यापि आकाङ्क्षा, अङ्गिनः अपि आकाङ्क्षा। एवं स्थानद्वये आकाङ्क्षा भवति चेत् प्रकरणम् इति उच्यते।
कार्यशालायाः आदौ किमासीत्? कार्यशालायां कः प्रविशति इति छात्रविषये आकाङ्क्षा आसीत् अस्माकं, खलु? छात्राणामपि आकाङ्क्षा आसीत् कार्यशालादिकं कुत्र प्रचलति, वयं भागं गृह्णीमः, परन्तु कुत्र चलति इति आकाङ्क्षा आसीत्। तर्हि उभयत्र आकाङ्क्षा, खलु? यथा लोके आकाङ्क्षा अस्ति, एवमेव वेदेपि आकाङ्क्षा भवति। इदानीं तिरुपतौ शेर् आटो इत्यादिकं बहु चलति। तस्यापि इच्छा अस्ति, आकाङ्क्षा जनाः के लभ्यन्ते, खलु? जनानामपि आकाङ्क्षा, प्रतीक्षां कुर्मः, खलु? मार्गे स्थित्वा जनानामपि आकाङ्क्षा भवति, कः आटो आगच्छति, कः आटो जनः आगच्छति, खलु? तर्हि उभयत्र आकाङ्क्षा। एवं बहुत्र अन्वेष्टुं शक्यते। कक्षायामपि कः अध्यापकः पाठयति, अध्यापकानामपि कः छात्रः आयाति, खलु? यथा लोके भवति तथा वेदेपि भवति। वेदे कुत्र इत्युक्ते दर्शपूर्णमासयागः गृहीतः, दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति एकं वाक्यं। तद् अङ्गीबोधकं वाक्यं। दर्शपूर्णमासयागः प्रधानयागः, प्रधानयागविधायकवाक्यं भवति दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत। यजेत इत्यत्र के अंशाः सन्ति? यजि धातुः तप्रत्ययः। तप्रत्यये के अंशाः सन्ति? लिङ्त्वम् आख्यातं। लिङ्त्वं कुत्र भवति? लिङ्लकारे भवति। अनन्तरम् आख्यातत्वं कुत्र भवति? आख्याते भवति। एवम् आख्यातेन लिङ्गा च किम् उच्यते? भावना उच्यते। भावनायां के अंशाः सन्ति? कति अंशाः सन्ति? त्रयः अंशाः सन्ति। किं किं? साध्याकाङ्क्षा, साधनाकाङ्क्षा इति कर्तव्यताकाङ्क्षा। तर्हि अत्रापि दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यत्रापि तप्रत्यये भावना उक्ता, खलु? तप्रत्यये भावना उक्ता। तत्र आकाङ्क्षात्रयं भवति। भावना इत्युक्ते आकाङ्क्षात्रयं। तर्हि आकाङ्क्षात्रयम् आगतं, खलु? तृतीयाकाङ्क्षा अस्ति इति कर्तव्यताकाङ्क्षा। तर्हि इति कर्तव्यताकाङ्क्षायां कस्य अन्वयः? प्रयाजानाम् अन्वयः, खलु? इति कर्तव्यताकाङ्क्षा नाम मह्यं कः उपकरोति, खलु? मह्यं कः सहकरोति इति आकाङ्क्षा। तर्हि आकाङ्क्षायां सत्यां कस्य अन्वयः? प्रयाजानाम् अन्वयः। प्रयाजविधायकवाक्यमस्ति समिधो यजति, खलु? यजति इत्यत्र अंशद्वयम्। एवं तप्रत्यये भावना, खलु? भावनायाम् आकाङ्क्षात्रयं। किं? प्रथमा आकाङ्क्षा साध्याकाङ्क्षा, किं नाम? साध्याकाङ्क्षा। साध्याकाङ्क्षायां कुत्र अन्वयः? दर्शपूर्णमासयागेन साकम् अन्वयः, खलु? एवं प्रयाजः अङ्गं, दर्शपूर्णमासयागः अङ्गम्। उभयत्र आकाङ्क्षा अस्ति। आकाङ्क्षापि अन्यस्मिन् विषये नास्ति, खलु? एकविषयिणी आकाङ्क्षा, खलु? मह्यं कः उपकरोति इति प्रधाने आकाङ्क्षा। एवं अङ्गे आकाङ्क्षा अस्ति, अहं कं प्रति उपकुर्यां, कं प्रति उपकारं करोमि इति उभयत्र आकाङ्क्षा आगता, खलु? उपकारविषये एव आकाङ्क्षा, उपकारकविषये आकाङ्क्षा, एकस्मिन् विषये आकाङ्क्षा, खलु? अतः अङ्गाङ्गे भावो जातः। यदि विषयभेदो भवति, आकाङ्क्षायां यदि भेदो भवति, नाम प्रयाजानाम् अन्यविषये आकाङ्क्षा, दर्शपूर्णमासयोः अन्यविषये आकाङ्क्षा, तदा प्रकरणं न भवति। परन्तु एकस्मिन् विषये एव आकाङ्क्षा, खलु? अत्रापि छात्राणाम् अध्ययनविषये आकाङ्क्षा, खलु? कः अध्यापयति, एवम् अध्यापकानामपि आकाङ्क्षा अध्ययनविषये एव, खलु? अतः किं प्रकरणम्? एकस्मिन् विषये आकाङ्क्षा। अत्रापि एकस्मिन् विषये एव आकाङ्क्षा, एकसम्बद्ध आकाङ्क्षा। अतः दर्शपूर्णमासप्रकरणे एतादृश प्रकरणं दर्शयति, खलु? दर्शपूर्णमासप्रयाजयोर्मध्ये प्रकरणं भवति। यथा लौकिकम् उदाहरणं, दग्धाश्वरथन्यायः ज्ञायते, खलु? रथस्य आकाङ्क्षा भवति, मम किम् अश्वाः के सन्ति,
खलु तेषाम् रथस्य अश्वः नष्टः इत्यतः अनन्तरम् अश्वस्यापि आकाङ्क्षा अस्ति अहं कं वहामि इति खलु रथविषये आकाङ्क्षा तर्हि एकस्मिन् विषये आकाङ्क्षा आगता खलु तर्हि किम् अत्र अत्र प्रकरणं भवति एतत् लौकिकम् उदाहरणम् अग्रे अनन्तरं किमुक्तं क्रियायाः एव विनियोगो प्रकरणे कस्य विनियोगः क्रियायाः एव अङ्गत्वेन ग्रहणं भवति कर्तव्यताकाङ्क्षायां क्रियायाः एव अन्वयः यथा लौकिकम् उदाहरणं दत्तं कुठारेण चिन्त्या खलु कस्य अन्वयः हस्तस्य अन्वयो न भवति खलु किमर्थं हस्तः द्रव्यं तर्हि तस्य अन्वयो नास्ति तर्हि क्रियायाः नाम का क्रिया भवति हस्तेन उद्यम्य निपात्य खलु उद्यमनं निपातनम् एतद्वयं भवति क्रिया भवति क्रियायाः एव अन्वयः हस्तस्य कथम् अन्वयः इत्युक्ते हस्तेन उद्यम्य निपातः खलु क्रिया पृष्ठभागेन अन्वयः अग्रे अनन्तरं किमुक्तं प्रकरणं द्विविधं किं महाप्रकरणम् अवान्तरप्रकरणं महाप्रकरणं नाम फलभावना सम्बन्धि प्रकरणं फलभावना सम्बद्धं यत् प्रकरणं भवति महाप्रकरणं फलभावना कुत्र प्रयाजवाक्ये भवति वा कुत्र भवति पूर्णमासाभ्यां स्वर्गकामो यजेत फलं किं स्वर्गकामपदेन कः बोधितः स्वर्गः बोधितः तर्हि स्वर्गः फलं फलबोधकभावना फलभावना खलु तर्हि फलभावना सम्बद्धं यत् प्रकरणमस्ति दर्शपूर्णमासागसम्बद्धं तत् किमस्ति महाप्रकरणम् अनन्तरम् अवान्तरप्रकरणं किम् एतावता अवान्तरप्रकरणं न पठितं खलु अग्रे आयाति अङ्गभावनासम्बद्धं प्रकरणमस्ति अवान्तरप्रकरणम् अङ्गभावना कुत्र अस्ति अङ्गबोधकवाक्ये भवति खलु अङ्गं किं प्रयाजबोधकवाक्यं किं समिधो यजति खलु कति सन्ति पञ्चवाक्यानि तर्हि दर्शपूर्णमासयोः केवलं पञ्चैव अङ्गानि वा अङ्गानि बहूनि सन्ति उदाहरणार्थं दत्तं पञ्च अङ्गानि प्रदर्शितं प्रयाजः इति एकं तर्हि प्रयाजबोधकं वाक्यं किं सो यजति वाक्यं तादृशवाक्ये विद्यमाना भावना अस्ति खलु लक्षणे अस्ति अङ्गभावना अङ्गभावना सम्बद्धं प्रकरणम् अवान्तरप्रकरणं प्रयाजस्थाने भवति उदाहरणम् अग्रे भवति अनन्तरं प्रकृतिविकृतिलक्षणं दत्तं खलु का नाम प्रकृति का नाम विकृति प्रकृतेः का समग्राङ्गोपदेशः सा प्रकृतिः अनन्तरं यत्र न समग्राङ्गोपदेशः सा विकृतिः नाम प्रकृतौ किं भवति यावन्ति अङ्गानि अपेक्षन्ते तावन्ति सर्वाणि भवन्ति अपेक्षितानि सर्वाणि अङ्गानि खलु विकृतौ किं भवति अपेक्षितानि सर्वाणि अङ्गानि न भवन्ति तादृश उदाहरणं लोके भवति एकम् उदाहरणं दीयताम् कश्चित् छात्रः सम्यक् पठति सर्वं जानाति तर्हि सर्वं विषयं जानाति इत्यतः सः प्रकृतिः इति वक्तुं कश्चित् छात्रः किं करोति किञ्चित् जानाति सर्वं न जानाति 100% न जानाति खलु अनन्तरं विकृतिः इति वक्तुं शक्यते अनन्तरं यः न जानाति सः किं करोति यः जानाति ततः ज्ञानं स्वीकरोति पृष्ट्वा एतद् अस्य समाधानं किम् खलु तर्हि किम् अतिदेशः सत्यं वा न वा यः जानाति सः किं वदति ज्ञानी उपदेशं यच्छति
एवमेव प्रकृतितः विकृतिं प्रति अङ्गानाम् अतिदेशो प्रकृतौ यानि अङ्गानि सन्ति तेषाम् अतिदेशो भवति विकृतिं। भवन्तः एकम् उदाहरणं यच्छन्ति वा? प्रकृतिविषये अथवा विकृतिविषये अथवा अतिदेशविषये। अध्यापकः प्रकृति, छात्रः विकृति। अध्यापकः सर्वं ज्ञात्वा वदति, छात्रः जानाति अनन्तरं स्वीकरोति। एवं यागेपि एवमेव विकृतौ सर्वाणि अङ्गानि भवन्ति, विकृतौ अङ्गानि अल्पानि भवन्ति खलु। एकमपि अङ्गं स्यात् अथवा 99% अपि स्यात् अथवा 90, परन्तु सर्वाणि अङ्गानि न भवन्ति। अनन्तरम् अग्रे अयं विषयः आगतो वा? किमस्ति? खादिरो यूपो भवति, औदुम्बरो यूपो। यूपो नाम एतादृशपदार्थः पशुबन्धनार्थं काष्ठविषये। तस्य मूलवृक्षः कः? तस्मात् वृक्षात् एतादृशयूपः इत्युक्ते एवं खदिरवृक्षेण नो चेत् उदुम्बरवृक्षेण। प्रकृतौ किमस्ति? खादिरो यूपो, खदिरवृक्षेण निर्मितः यूपः इत्युक्तं प्रकृतौ। प्रकृतौ किमुक्तम्? औदुम्बरो यूपो। यूपः समानः कः? सः यूपः पार्श्वे अस्ति काष्ठविषये। अनन्तरं वृक्षे भेदो जातः। कीदृशभेदः? पूर्वं खदिरवृक्षः आसीत्, तत्स्थाने औदुम्बरवृक्षः आगतः। अत्र प्रकरणं भवति वा? औदुम्बरत्वस्य ग्रहणं कथं? केन प्रमाणेन? विकृतौ प्रकरणेन खलु। अयमेव विषयः जातः ह्यः परह्यः। अग्रे अनन्तरं बाधः आगतः। बाधः द्विविधः, अप्राप्तबाधः, प्राप्तबाधः। प्राप्तबाधः कस्मिन् विचार्यते? तृतीयाध्याये। अतः तार्तीयबाधः इति उक्तं। अनन्तरं दशमाध्याये कश्चन बाधो भवति, सः कः? प्राप्तबाधः खलु। अनन्तरं प्राप्तबाधे भागत्रयं। भवतां पुरतः प्रत्याम्नानात्, अर्थलोपात्, प्रतिषेधात्। किञ्चित् यद् पृच्छते तद् वक्तव्यं। भवति गच्छामः इति। अग्रे आगम्यते चेत् वरं, सर्वाः अग्रे आगम्यते चेत् वरं। अनन्तरं बाधः त्रिविधः, प्रत्याम्नानात् बाधः, अर्थलोपात् बाधः, प्रतिषेधात् बाधः। उदाहरणं किमस्ति? अग्रे गम्यते। अर्थलोपात् बाधस्य उदाहरणम् एतद् उक्तं वा? एकवारं वदामि, इतः मया वक्तव्यम्। प्रकृतौ अस्ति व्रीहीन् अवहन्ति। अवहननं नाम कुट्टन्, व्रीहि नाम चतुशतण्डुलः। जनाः अधिकाः सन्ति वा? वो चिल्का रहता है ना, चावल के बाहर जो चिल्का रहता है, उसका निकालने के लिए क्या करना है? कूटना ही आवाहनन बोलते हैं। जो क्रिया है वो आवाहनन कहते हैं। आवाहन करके क्या करना है? चिल्का निकालना है। పొట్టు ఉంటుంది కదా, పొట్టు తీసేయాలి. ఎట్లా తీసేయాలి?
పంచాలి. ఇలా. ఆ వాక్యం వికృతికి వెళుతుంది. ప్రకృతి యాగం నుంచి వికృతికి వెళుతుంది. ప్రకృతి యాగాత్ వికృతి యాగం ప్రతి వాక్యం గచ్చతి. వాక్యస్య विकृतिः का इत्युक्ते प्राजापत्यं घृते चरुं निरूपेत् कृष्णम् आयुष्कामः इति वाक्येन एका इष्टिः इष्टिः तत्र द्रव्यं किं सुवर्णशकला बंगारम में బంగారం పీస్ దానికి ఏముంటే పొట్టు ఉంటుందా चिल्का रहता है क्या सोने में ये तो चिल्का निकालना नहीं तो विमोकः न कर्तव्य तो विमोकस्य अपेक्षा नास्ति तर्हि किं कर्तव्यम् अर्थलोपात् इति नाम दत्तम् अर्थः नाम प्रयोजनं प्रयोजनं नास्ति इत्यतः किं कर्तव्यं देशो भवति बाधः क्रियते तावत् एवं स्वीक्रियते प्राप्तबाधः इति विषयः प्राप्तं तस्य विषयः अन्यः अस्ति परन्तु एवं स्वीक्रियताम् अतिदेशात् प्राप्तम् अनन्तरं तस्य बाधः किमर्थं बाधः प्रयोजनं नास्ति कृतौ तुषाः एव न सन्ति तुषाणां निर्मूलनं नापेक्षितं सः अवहननं नापेक्षते एवम् अर्थलोपात् अवहननस्य बाधः अनन्तरम् अग्रे प्रतिषेधात् बाधः कति ऋत्विजाः भवन्ति यागे चत्वारः के तेषां नाम किमपि होता भवति अनन्तरं तर्युः गाता ब्रह्मा खलु तत्र होता इति कश्चित् भवति चतुर्वेदीयः कः प्रकृतौ किमस्ति होतृवर्णनमस्ति तद् विकृतिं प्रति आगतं महापितृयज्ञे आगतं तत्र निषेधः क्रियते न होतारं वृणीत होतृवर्णकार्यं निषेधः कृतः एवं प्रकृतितः प्राप्तमस्ति होतृवर्णनं प्राप्तं तस्य निषेधः क्रियते न होतारं वृणीत अतः नामागतं प्रतिषेधात् इदं प्रतिषेधवाक्यं निषेधवाक्यं नाम निषेधः निषेधः कृतः होतृवर्णनं कर्तव्यम् एवं निषेधः कृतः इत्यतः बाधः अनन्तरम् अग्रे अनन्तरं प्रकृतौ अस्ति कुशमयं बर्हिर्भवति कुशेन निर्मितं बर्हिः विकृतौ किमस्ति शरमयं बर्हिः शरेण निर्मातव्यं नाम किं तस्य भेदः पूर्वं कुशः आसीत् कुशा काशा यवा दूर्वा इति दश भासन्ति तद् भिन्नतया शरस्य ग्रहणं शरमयं बर्हिर्भवति इति कुशस्थाने शरस्य पठनमस्ति खलु तत्स्थाने आगतम् अतः प्रत्याम्नानात् स्थाने एतद् पठितमस्ति आम्नायः आम्नानं प्रति आम्नानं तर्हि कुशस्थाने शराणां पठनमस्ति इत्यतः कुशानाम् उपयोगः न क्रियते वा कुशानां प्राप्तिर्जाता अनन्तरं शरैः बाधः क्रियते शराणां विनियोगः विकृतौ एतत् किं प्रत्याम्नानात् बाधः एवं बाधः त्रिविधः भवति इदानीं ग्रन्थं पश्यामः प्राकृतस्य तु अङ्गस्य विकृतौ चोदकप्राप्तस्य प्रत्याम्नानात् अर्थलोपात् प्रतिषेधात् वा यः बाधः सः प्राप्तबाधः खलु अवगतं वा प्राकृतस्य तु अङ्गस्य प्रकृतौ यद् अङ्गं पठितमस्ति तादृश अङ्गम् इदानीं स्मर्तव्यं चित्रे दर्शितं विकृतौ चोदकप्राप्तस्य विकृतियागे चोदकः नाम अतिदेशः अतिदेशात् प्राप्तस्य प्रत्याम्नानात् पठितम् इदानीं दर्शितम् अनन्तरम् अर्थलोपः आदौ दर्शितः अनन्तरं प्रतिषेधात् छेदात् यः बाधः खलु
प्रकृतौ विद्यमानस्य पदार्थस्य यः बाधः जातः सः प्राप्तबाधः। सः प्राप्तिः जाता अनन्तरं बाधः, सः प्राप्तबाधः इति। अनन्तरं न ज्ञायते चेत् पृच्छन्तु। चित्रं दर्शितं झटिति गच्छामि। 4 पुटानि पाठनीयानि सन्ति। एतत् पदार्थस्य बाधः, अतिदिष्टस्य पदार्थस्य अङ्गस्य बाधः खलु। अतिदेशस्य बाधो न भवति, अतिदेशः प्रापयति अनन्तरं बाधविचारः। बाधः कदा भवति? प्राप्ते सति। प्राप्ते सति बाधः न भवति। कश्चित् लघु बालकः चाक्लेट् खादति, चाकलेहं खादति, यदा खादति तदा वक्तुं शक्यते भवता एतत् न भोक्तव्यम् इति। तदां न खादति चेत् तदा निषेधस्य अपेक्षा नास्ति। तदा न खादति, किमर्थं निषेद्धव्यं? तदा न भक्षणीयम्, अपेक्षा नास्ति। प्राप्ते सति बाधः। प्राप्तिः के अतिदेशेन, अतिदेशानन्तरं बाधः। मीमांसायां कति अध्यायाः सन्ति? 12 अध्यायाः सन्ति। दशमाध्यायस्य नाम किम्? सप्तमाध्यायस्य नाम किम्? अतिदेशः। अध्यायस्य नाम अतिदेशः। दशमाध्यायस्य नाम बाधा। किमर्थं? पूर्वं प्राप्ति अनन्तरं बाधा। यथा प्राकृतानां कुशानां प्रतिकूलशराम्नानात्, शराणां पठनमस्ति खलु। कुशस्थाने शराणां पठनं। यथा वा अवघातस्य कृष्णलेषु वैतिष्यरूप प्रयोजनलोपात्। फुल स्टॉप अस्ति खलु। यथा वा अवघातस्य कृष्णलेषु, कृष्णलेषु नाम तत्र किं? वैतुष्यरूप प्रयोजनलोपात्। लोपात् बाधः। विमोकस्य अपेक्षा प्रयोजनं न। प्रयोजनं क्रियते चेत् अवहननं किमपि भवति वा? तथा एव न सन्ति, ते निर्मूलनं न भवति। यथा वा पित्रेष्टौ गोत्रवर्णनस्य न होतारं वृणीते इति प्रतिषेधः। तदपि दृष्टं खलु। पित्रेष्टौ किं जातं? न होतारं वृणीते वाक्यमस्ति। अतः होतृवर्णनम् आगतं, तस्य निषेधः क्रियते। केन क्रियते? एवमेव प्रकृते किं जातं? औदुम्बरस्थाने औदुम्बरत्वेन च खादिरत्वबाधः प्राप्तबाधः एव। खादिरत्वस्य प्राप्तिः प्रकृतितः विकृतिम्। अनन्तरं किं जातं? विकृतौ किं विहितम्? औदुम्बरत्वं विहितं। तेन बाधः, प्राप्तबाधः एव वक्तव्यः चरकुशन्यायेन। कुशस्थाने किमस्ति? इदानीम् उदाहरणे विषये उदाहरणं जातं। दाष्टान्तिके किमस्ति? प्रकृतिस्थाने किमस्ति? खादिरत्वम्। उदाहरणे जातं। स्थाने खादिरत्वमस्ति, चरस्थाने किमस्ति? औदुम्बरत्वम्। औदुम्बरत्वेन यथा चरेण कुशस्य बाधः क्रियते, एव औदुम्बरत्वेन खादिरत्वस्य। तदेव उक्तं चोदकस्य च खादिरत्वविषयत्वे औदुम्बरत्वेन च खादिरत्वबाधः प्राप्तबाधः एव वक्तव्यः शरकुशन्यायेन। न्यायः नाम एकैकम् अधिकरणं। मीमांसायां न्यायाः इति न्यायः। एकैकेन अधिकरणेन न्यायः उत्पादितो अन्तः प्रयोजनं न्यायः इति नाम। चोदकस्य च खादिरत्व अविषयत्वे प्राप्त्यभावात् तदनुपपत्तिः स्यात्। भवत्याः यः प्रश्नः आसीत् तस्य समाधानं किं? चोदकस्य च चोदको नाम अतिदेशः, अतिदेशस्य खादिरत्व अविषयत्वे। खादिरत्वम् अतिदेशस्य विषयो न भवति। अतिदेशः खादिरत्वं न प्रापयति चेत् तर्हि किं भवति? प्राप्त्यभावात्, प्राप्तिरेव न भवति।
खादिरत्वस्य तदनुपपत्तिः स्यात् चरकुशन्यायेन बाधः भवति स्म। अनन्तरम् अग्रे समाधानं दीयते। पूर्वतनम् एकवारं स्मर्यताम्। समाधानम् इदानीं दीयते, उच्यते किम्? तार्तीयप्रमाणविनियुक्तेन इतरस्य बाधनं तावत् अप्राप्तबाधनम्। कः अर्थः? भवद्भिरेव उक्तम् इत्याध्याये बाधः अप्राप्तबाधः खलु। तार्तीयप्रमाणविनियुक्तेन इत्याध्याये प्रमाणानि उक्तानि। कानि प्रमाणानि इत्यादीनि खलु। एतावता पठितम्। वाक्यम् करणम् इत्याध्याये प्रमाणानि इमानि भवन्ति। तादृशप्रमाणैः विनियुक्तेन इतरस्य बाधनं नाम दुर्बलप्रमाण उक्तस्य दुर्बलप्रमाणेन उक्तस्य बाधनं यदस्ति तदेव अप्राप्तबाधनं। प्रकरणञ्च तार्तीयं। प्रकरणं कस्य कीदृशं प्रमाणं? कुत्र विद्यमानं प्रमाणं? प्रकरणं तृतीयाध्यायस्य विषयो भवति प्रकरणं खलु। तर्हि तार्तीयं जातं। तेन तद्विनियुक्त औदुम्बरत्वेन इतरस्य बाधनम् अप्राप्तबाध एव खलु। प्रकरणप्रमाणेन कः चलति? प्रकरणं तृतीयाध्याये अप्राप्तबाधः उच्यते। तर्हि तद्विनियुक्तेन प्रकरणविनियुक्तेन प्रकरणेन विनियोगः इत्युक्तः। प्रकरणविनियुक्तेन औदुम्बरत्वेन इतरस्य खादिरत्वेतरस्य बाधनम् अप्राप्तबाधः। न हि वैकृतेन प्राकृतबाधः प्राप्तबाधः इति कुलधर्मः। नाम कः अर्थः कुलधर्मो? केचन दौर्ष्ट्यम् आचरन्ति। किं वदन्ति? अस्माकं कुलधर्मः खलु, अस्माकं कुले एवमेव प्रचलति खलु। कदाचित् भाषन्ते, वदन्ति अस्माकं कुल युक्तम् आचरन्ति, अस्माकं कुल एवमेव वैकृतेन प्राकृतबाधनं। प्राकृत नाम प्रकृतौ पठितस्य विद्यमानस्य देशात् प्राप्तस्य विकृतौ यः बाधः सः प्राप्तबाधः इति एतावता उक्तं। परन्तु प्राप्तबाधः एव भवति इति तदा अध्याये यः बाधः उक्तः सामान्यतया उक्तं प्राप्तबाधः, परन्तु अयं प्राप्तबाधः एव भवति 100%। किमो न तर्हि किं? वस्तुतस्तु प्राप्तबाधः एव प्राप्तबाधः अपि भवति। तर्हि प्रकृतविषये एतावता उक्तम् अप्राप्तबाधः, इदानीम् उच्यते प्राप्तबाधः। तर्हि प्राप्तिः केन? अतिदेशेन। अतिदेशात् प्राप्तस्य अनन्तरं बाधः। पूर्वं किम् उक्तं? प्रकरणं स्वीकृत्य उक्तं खलु। यतोहि तृतीयाध्यायस्य प्रमाणं भवति प्रकरणं। तृतीयाध्यायप्रमाणैः किं क्रियते? अप्राप्तबाधनं क्रियते। अतः प्रमाणम् आश्रित्य उक्तम् अप्राप्तबाधः। अनन्तरं दशमाध्यायस्य विषयं स्वीकृत्य उच्यते इदानीं प्राप्तबाधः। वस्तुतस्तु प्राप्तबाधः एव अयं, न च खादिरत्वस्य चोदकविषयत्वेन प्राप्त्यभावात् कथं तद्बाधः प्राप्तबाधः। इदानीं प्रश्नः, पूर्वं किमुक्तम्? अप्राप्तबाधः इत्युक्ते, इदानीं प्राप्तबाधः इति दीयते। तर्हि प्राप्तबाधः कथं भवति? किमर्थं? खादिरत्वस्य चोदक अविषयत्वेन। चोदको नाम अतिदेशः। अतिदेशः खादिरत्वं नानयति, रूपमात्रम् आनयति खलु। तेन किं जातं? खादिरत्वस्य प्राप्तिर्नास्ति। अतिदेशः खादिरत्वमेव नानयति, भवता आनयति एतावता उक्तं। सः यूपमानयति खादिरत्वं, परन्तु वस्तुतः नास्ति, केवलं यूपांशम् आनयति, खादिरत्वांशं नानयति। प्राप्त्यभावात् कथं तद्बाधः प्राप्तबाधः? खादिरत्वस्य यः बाधो अस्ति अयं प्राप्तबाधः कथं खलु।
एतत् किं बुद्धिवैषद्यार्थम् उच्यते। पूर्वम् अप्राप्तबाधः एवं प्रकारेण भवति, इदानीं प्राप्तबाधः एवं प्रकारेण भवति। तद्विषयत्वेन वा तेन एव नैराकाङ्क्षात् न औदुम्बरत्वे प्रकरणं विनियोजकं स्यात् इति वाच्यम्। शास्त्रे न च आरभ्य वाच्यं तद्विषयत्वे, विषयत्वे नाम अतिदेशविषयत्वे। अतिदेशः यदि खादिरत्वम् आनयति, अतिदिशति, तदा किं भवति? तद्विषयत्वे वा तेनैव नैराकाङ्क्षा, तेन नाम खादिरत्वस्य, खादिरत्वेन नैराकाङ्क्षा, नैराकाङ्क्षं तस्य कृते वृक्षः अपेक्षते। खदिरवृक्षः लब्धः, क्रिया लब्धा, आकाङ्क्षा शान्ता। खलु वृक्षं विना किं भवति? रूपस्य निर्माणं न भवति। एकः वृक्षः अपेक्षते। प्रकृतितः कः वृक्षः आगतः? खदिरवृक्षः आगतः। तर्हि वृक्षविषये आकाङ्क्षा शान्ता। तर्हि आकाङ्क्षा शान्ता चेत् किमुक्तं? नैराकाङ्क्षा। वृक्षविषये आकाङ्क्षा आसीत्, तेन वृक्षेण निर्माणं कर्तव्यम्। आकाङ्क्षा शान्ता इत्यतः नैराकाङ्क्षात् न औदुम्बरत्वे प्रकरणं विनियोजकम्। एतावता किमुक्तम्? औदुम्बरत्वस्य ग्रहणं केन प्रमाणेन? प्रकरणप्रमाणेन। परन्तु तद् न भवति। किमर्थम्? अतिदेशेन प्राप्तिर्नास्ति इति प्राप्तबाधो न भवति इति एकम्। यदि अतिदेशेन प्राप्यते तर्हि केन वृक्षेण यूपस्य निर्माणं कर्तव्यम् आसीत्, इच्छायाः शान्तिरागता, खदिरवृक्षः आगतः अतिदेशः इत्यतः। खलु तर्हि किं? वृक्षविषये आकाङ्क्षा शान्ता, तेन औदुम्बरत्वस्य ग्रहणं न भवति। खलु खदिरवृक्षेण यूपस्य निर्माणं कर्तव्यम् इति यदा ज्ञातं, पुनः केन वृक्षेण मया निर्मातव्यम् इति केवलं यूपमात्रम् अतिदिष्टं चेत् तदा आकाङ्क्षा भवति न केन। परन्तु अतिदेशेन यूपमात्रं नागतं। खलु किमागतं? खादिरत्वमपि आगतम्। अतिदेशविषयत्वे खादिरत्वम् आयाति, परन्तु प्रकरणं न भवति। अतिदेश अविषयत्वे प्रकरणं भवति, परन्तु प्राप्तबाधो न भवति। खलु एवम् एकः पक्षः स्वीक्रियते चेत् एकः दोषः, अन्यः पक्षः स्वीक्रियते तत्र दोषः। तदेव उच्यते प्रकरणं विनियोजकं न स्यात् इति वाच्यं। प्रकरणं पूर्वं न अस्ति खलु। न हि प्राप्तबाधस्थले चोदकेन पदार्थाः प्राप्यन्ते। इदानीम् उच्यते अन्तस्थं किमस्ति अतिदेशे? खलु प्राप्तबाधस्थाने किं भवति? अतिदेशः कीदृशं पदार्थं प्रापयति इत्युक्ते प्राप्तबाधस्थले चोदकेन पदार्थाः न प्राप्यन्ते, पदार्थान् नानयति। खलु तथा सति शास्त्रप्राप्तेन बाधः न स्यात्। यदि प्रापयति किं भवति? तदपि शास्त्रम्, एतदपि शास्त्रम्। तर्हि शास्त्रप्राप्तेन शास्त्रेण बाधः क्रियते चेत् तत्र बाधो न भवति, निषेधः क्रियते बाधो न भवति। किं भवति? विकल्पः भवति। समबलयोर्मध्ये विकल्पः। शास्त्रेण प्राप्तं, शास्त्रेण निषेधः कृतः, तर्हि विकल्पो भवति। बाधः कदा भवति? रागात् प्राप्तिः अथवा भ्रमात् प्राप्तिः, शास्त्रेण निषेधः, तदा बाधः भवति। तदेव उच्यते न हि प्राप्तबाधस्थले चोदकेन पदार्थाः प्राप्यन्ते, तथा सति शास्त्रप्राप्तेन बाधः न स्यात्। किं तर्हि? तान् एव पदार्थान् वस्तुतः प्रापयति ये विकृतौ न बाध्यन्ते। एतद् अन्तस्थमागतं। किं? विकृतौ पदार्थाः अतिदिष्टाः भवन्ति, परन्तु के पदार्थाः इत्युक्ते येषां बाधो नास्ति। प्रत्याम्नानात् इत्यादिकम् उक्तं। तादृश अग्रे बाधो येषां पदार्थानां न भवति, तादृशपदार्थानामेव सर्वेषाम् अतिदेशः। तर्हि एतावता उक्तं खलु पदार्थानां तस्यापि अतिदेशः, खादिरत्वस्यापि अतिदेशः। तर्हि किमर्थम् उक्तम् इत्युक्ते उच्यते ते च पदार्थाः प्रकृतिवत् शब्देन प्राप्यन्ते इति भवति पुरुषस्य भ्रान्तिः।
अस्माकं भ्रमः। तो हि प्रकृतिवत् विकृतिः कर्तव्या इति उच्यते शास्त्रे, खलु। प्रकृतिवत्, जैसे प्रकृति है कि विकृति याग चलता है बोल के मन में रहता, ऊपर ऊपर से देख के, ठीक है नहीं। प्रकृतिवत् विकृतिः कर्तव्यानि అతిదేశ శాస్త్రం. ఆ శాస్త్రాన్ని చూసి ఏం తెలుస్తుంది? ప్రకృతివత్ వికృతి కర్తవ్య, ప్రకృతిలాగే వికృతి యాగాన్ని చేయాలి అని అనిపిస్తుంది. కానీ ప్రకృతిలాగే అన్ని 100% అలాగే చేయం, కొద్దిగా డిఫరెన్స్ ఉంటుంది, తేడా ఉంటుంది. ఎట్లా? ते च पदार्थाः प्रकृतिवत् शब्देन प्राप्यन्ते. प्रकृतिवत् विकृतिः कर्तव्या इति शास्त्रम्. प्रकृतिवत्, प्रकृति जैसे. प्रकृतौ शतम् अंगानि सन्ति, विकृतौ अपि तान्येव शतम् अंगानि कर्तव्यानि इति मन्यते. तद् भ्रमात्. तदेव उच्यते प्राप्यन्ते इति भवति पुरुषस्य भ्रान्तिः. यथा प्रकृतौ कृतं तथा विकृतौ कर्तव्यम्. तो यथा कृतमस्ति तथा विकृतौ अपि शतम् अंगानि सन्ति चेत् तथैव शतम् अंगानि इति मनसि भवति. किमर्थं? प्रकृतिवत् विकृतिः कर्तव्य, चलो. प्रकृति जैसे नहीं होता है, डिफरेंस अलग प्रकार से करने से प्रकृति जैसे नहीं होता है, लेकिन नहीं अलग हो जाता है. ये प्रकृति में जैसे अनुष्ठान किए सेम करना है बोल के मन में लगता है. यथा प्रकृतौ कृतं तथा विकृतौ कर्तव्यमिति सर्वे पदार्थाः प्राकृताः कर्तव्याः इति. प्रकृतौ ये पदार्थाः सन्ति ये सर्वे पदार्थाः मया विकृतौ कर्तव्याः इति बात भवति. अतश्च भ्रान्तिप्राप्ताः खादिरत्वादयः शास्त्रप्रतिपन्नैः औदुम्बरत्वादिभिः बाध्यन्ते इति भवति तद्बाधः प्राप्तबाधः. एवं प्राप्तिः तर्हि केन प्रमाणेन? केन प्राप्तिः? भ्रमेण प्राप्तिः, खलु. तदेव उक्तं भ्रान्तिप्राप्ताः सः तिदेशः किं करोति? न प्रापयति. तेषां पदार्थानां बाधो भवति, तेषाम् अतिदेश एव न भवति वस्तुतः. परन्तु प्राप्तबाधः इति किमर्थम् उक्तं? दशमाध्याये प्राप्तबाधः, तृतीयाध्याये अप्राप्तबाधः इति किमर्थम् उक्तं? भ्रमात् प्राप्तिः. अतश्च भ्रान्तिप्राप्ताः खादिरत्वादयः शास्त्रप्रतिपन्नैः औदुम्बरत्वादिभिः, शास्त्रप्रतिपन्नैः शास्त्रबोधितैः शास्त्रेण ज्ञातैः औदुम्बरत्वादिभिः बाध्यन्ते. एवं शास्त्रेण भ्रमस्य बाधः, शास्त्रेण प्राप्तस्य शास्त्रेण बाधः न भवति, खलु. भ्रमात् प्राप्तस्य शास्त्रेण बाधः भवति. भ्रान्त्या प्राप्तस्य शास्त्रेण बाधः. एवं बाध्यन्ते इति भवति तद्बाधः प्राप्तबाधः. न च भ्रान्ति प्रतिपन्नेन वैधि आकांक्षा निवर्तयितुं शक्यते. कश्चित् बालकः इच्छति चाकलेट्, चाकलेयः, अनन्तरं किं किञ्चित् चाकलेयः न भवति, सः नास्ति. सः भ्रमेण चिन्तयति अत्र चाकलेयः अस्ति, अहं खादामि. भ्रान्त्या तर्हि किं? चाकलेयः प्राप्तः, परन्तु आकांक्षा शान्ता भवति वा? बालकस्य आकांक्षा शान्ता न भवति. मया चाकलेयः भोक्तव्यः इति इच्छा अस्ति. समात् यः चाकलेयः प्राप्तः तेन आकांक्षायाः शान्तिर्न भवति, खलु. एवं भ्रान्तिप्रतिपन्नेन आकांक्षायाः शान्तिर्न भवति. शास्त्रे तथा लोके भवति तथा शास्त्रे. यथा भ्रान्तिप्राप्ताः खादिरत्वादयः, खादिरत्वं किं? भ्रान्त्या प्राप्तं, भ्रमः आसीत्. खादिरत्वमपि अतिदेशात् विकृति आगतं, केवलं यूपमात्रम् आगतं, अंशाः आगताः, खादिरत्वांशः नागतः. खादिरत्वादयः शास्त्रप्रतिपन्नैः औदुम्बरत्वादिभिः बाध्यन्ते. न च भ्रान्तिप्रतिपन्नेन वैधि आकांक्षा निवर्तयितुं शक्यते, खलु. विधेः आकांक्षा अस्ति. का आकांक्षा? साध्यं साधनम् इत्यादि. अनन्तरम् एवं यूपविषये आकांक्षा, किं? वृक्षविषये आकांक्षा, खलु.
येन वृक्षेण यूपः निर्मेयः इति। तदा भ्रान्त्या किम् आगतं? खादिरत्वम् आगतं। खदिरवृक्षः आगतः, खदिरवृक्षेण निर्मातव्यं भ्रमात्। एवं भ्रान्त्या प्राप्तेन खदिरेण आकाङ्क्षायाः शमनं। अवगतं वा? वैधि आकाङ्क्षा निवर्तयितुं शक्यते। तस्मात् युक्तमुक्तम् उभयाकाङ्क्षारूप प्रकरण संभवात् विकृतौ प्राकृत अंग अनुवादेन विधीयमानानाम् औदुम्बरत्वादीनां प्रकरणं विनियोजकम्। तर्हि इदानीं किं जातम्? अस्य अर्थः भवद्भिः वक्तव्यः। उक्तम् येन केनापि अथवा यया कयापि उच्यते वा? वर्क्शाप् खलु एतत्, कार्यं स्यात्। केनापि उच्यते वा? तस्मात् युक्तमुक्तम् उभयाकाङ्क्षारूप प्रकरण संभवात्। सुलभमस्ति। प्रकरणं नाम किम्? उभयाकाङ्क्षा। उभयाकाङ्क्षा प्रकरणं तत् संभवति कुत्र? अत्र अस्मिन् विषये। तर्हि किं कर्तव्यं? विकृतौ प्राकृताङ्ग अनुवादेन। विकृतौ किं कृतं? प्राकृतम् अङ्गं किमासीत्? प्रकृतौ विद्यमानम् अङ्गं उपांशम् अनूद्य अनुवादेन विधीयमानानाम् औदुम्बरत्वादीनाम्। औदुम्बरत्वस्य विधानं कृतं कुत्र? विकृतौ कृतं खलु। विधीयमानानाम् औदुम्बरत्वादीनां प्रकरणं विनियोजकम्। प्रकरणं किं करोति? विनियोगं करोति। विनियोगो नाम विनियोगो वा? विनियोगविधिः। विनियोगविधेः लक्षणं किम्? अङ्गप्रदान सम्बन्धबोधको विधिः। तर्हि विनियोगो नाम अंगप्रदान संबंधः खलु। अंगत्वेन अन्वय, अंगत्वेन अन्वयबोधनं खलु। तर्हि इदानीं किं जातम्? औदुम्बरत्वस्य ग्रहणं केन प्रमाणेन? प्रकरणप्रमाणेन। किमर्थम्? उभयाकाङ्क्षा सम्भवा। कस्य कस्य आकाङ्क्षा? उभयाकाङ्क्षा नाम रूपस्यापि आकाङ्क्षा, अनन्तरम् औदुम्बरत्वस्यापि आकाङ्क्षा। आदिरत्वं नागतम्। औदुम्बरत्वस्यापि आकाङ्क्षा, यूपस्यापि आकाङ्क्षा। अनन्तरम् एतादृशं किम् अन्यत् उदाहरणं दीयते? एकम् उदाहरणं समाप्तम्। अग्रिमम् उदाहरणं दीयते। अग्रे गम्यताम्। नेक्स्ट नेक्स्ट एतत् भ्रान्तिप्रतिपन्नस्य इति। भ्रान्तिप्रतिपन्नेन भ्रमात् प्राप्तेन आकाङ्क्षायाः शमनं खलु। यथा रज्जौ कः भ्रमः भवति? सर्पः इति भ्रमः। परन्तु रज्जुः दशति वा? सर्पः दशति। एवं कार्यं किमपि न भवति। एवं भ्रमात् किं स्वीक्रियते? रज्जुं दृष्ट्वा सर्पः इति स्वीक्रियते, परन्तु कार्यं न भवति। एवं किम् आदिरत्वं किम् आगतं? ब्रह्म आकाङ्क्षां शामयति। अग्रे अयं विषयः द्रष्टव्यः। इदानीं किमस्ति पश्यतु। वृषदाज्येन अनुयाजान् यजति इति। राज्येन अनुयाजान् यजति। प्रयाजो नाम प्रयाजवत् अङ्गविशेषः। तावता प्रयाजः प्रयाजः इति यदङ्गं भवति अनुयाजः। यो अनुयाजः त्रयः भवन्ति। द्रव्यं किं? वृषदाज्यं। दाज्यद्रव्येन अनुयाजानाम् अनुष्ठानं। प्रकृतौ किं क्रियते? केवलम् आज्येन क्रियते। तो किमस्ति? केवलम् आज्यं। विकृतौ किमस्ति? पृषदाज्यमस्ति। आज्यं तु समानं। प्रकृतौ अपि आज्यमासीत्, अत्रापि आज्यमस्ति, परन्तु एतत् किम्? ईषत् विशिष्टं। पृषदाज्यं। पृषत् नाम किं? दधिमिश्रितम् आज्यं। दधिमिश्रितम् आज्यं पृषदाज्येन अनुयाजानाम् अनुष्ठानं कर्तव्यम्। पूर्वं किम् आसीत्? यूपः समानः।
तौ अपि व्यूपः आसीत् विकृतौ अपि व्यूपः आसीत् पूर्वं तु खादिरत्वम् आसीत् अनन्तरं किम् आसीत् औदुम्बरत्वम् आगतम् अत्र पूर्वं किं केवलम् आज्यम् आसीत् केवलाज्यस्थाने पृषदाज्यम् आगतम् यथा औदुम्बरत्वम् आगतं तथा पृषत्वम् आगतम् समानता अस्ति साम्यमस्ति अतः प्रकरणेन प्राकृताङ्गम् अनुज्ञा विकृतौ विहितमस्ति अतः अत्रापि प्रकरणं भवति आचार्य वाक्यं पश्यन्तु एवं पृषदाज्येन अनुयाजान् यजति इति प्राकृत अनुयाज अनुवादेन अनुयाजः अस्ति प्रकृतौ अस्ति किं प्रति आगतः तादृश प्राकृतं यत् प्राकृतः यः अनुयाजः तद् किं कृतिं प्रति आगतः तादृश अनुयाजम् अनूद्य किं कृतं विधीयमानं पृषदाज्यं राज्यस्य राज्ये तद् न जुहोति किं विधीयते न जुहोति दधि विधीयते तदर्थं क्या अस्ति अत्रापि पृषदाज्येन पृषदाज्यं विधीयते तद् न जुहोति होमः किं भवति साध्यं भवति साध्यं खलु अत्र किं साध्यं द्वितीया कुत्र अस्ति द्वितीया अस्ति चेत् साध्यं द्वितीया अस्ति चेत् साधनं ये साधनत्वं तदेव विधीयते इति द्वितीया अस्ति साध्यमिति फलमिति स्वीक्रियते तर्हि अत्र साध्यं किं राजा राजः साध्यं राज्यं साधनं तदेव उक्तं किं प्राकृत अनुयाज अनुवादेन विधीयमानं पृषदाज्यम् अतः अनुयाजाः आगताः तान् अनूद्य पृषदाज्यं विहितम् इति पृषदाज्यमपि प्रकरणात् विकृत्यङ्गं प्रकरणप्रमाणे विकृतिं इति केचन आचार्याः एवं कुर्वन्ति पूर्वतनम् उदाहरणं यथा अस्ति तथैव एतदपि अतः अत्रापि प्रकरणं कृतवन्तः अस्मत्तातचरणास्तु एवम् आहुः ग्रन्थकाराणां तातचरणा ते किं वदन्ति पृषदाज्यं हि अनुयाज अनुवादेन विधीयते एतत् समानं पूर्वमपि तथैव उक्तं खलु अनुयाजम् अनूद्य पृषदाज्यं विधीयते तथा होमम् अनूद्य दधि विहितं तद्वदेव अनुयाजम् अनूद्य पृषदाज्यं विहितं तत्स्वरूपे अनर्थक्यप्राप्तौ तत्स्वरूपे नाम अनुयाजस्वरूपे पृषदाज्यं विना अनुयाजस्य अनुष्ठानं भवति वा न वा भवति येन द्रव्येण केवलम् आज्येन भवति येन कदाचित् स्यात् इदानीं किं येल्लो कलर् अस्ति एतत् शर्ट् पीताम्बरा पीतत्वं नास्ति चेत् शर्ट् न भवति वा एतत् टैल्स् न भवति चेत् न भवति स्थापयामि खलु पृषदाज्यं विनापि अनुयाजानम् अनुष्ठानं भवति तर्हि किं तर्हि एतद् व्यर्थं पृषदाज्यं व्यर्थम् इति केवलम् अनुयाजार्थम् अनुयाजानम् अनुष्ठानार्थं पृषदाज्यं स्वीकृतम् इति स्वीक्रियमाणे पृषदाज्यं व्यर्थं किमर्थं तद्विनापि भवति तर्हि तदेव वदति तत्स्वरूपे अनुयाजस्वरूपे अनर्थक्यप्राप्तौ केवलम् अनुयाजस्य स्वरूपार्थम् अनुयाजस्य आकारार्थम् अनुयाजानम् अनुयाज्यम् अस्ति पृषदाज्यं व्यर्थं भवति तद्विनापि भवति पृषदाज्यं विनापि अनुयाजानम् अनुष्ठानम् अतः तैः एव विकृत्य पूर्वं लक्षयितुं युक्तं किं कर्तव्यम् अपूर्वं कल्पनीयं भवति पूर्वसाधनीभूत अनुयाजार्थम् इति वक्तव्यं नाम अपूर्वं प्रति साधनम् इति अपूर्वं द्वयमस्ति किम् अनुयाजानाम् अनुष्ठानेनापि अपूर्वं भवति विकृतिप्रधानस्य तर्हि किम् अपूर्वं साध्यम् यस्य कस्यापि अनुष्ठानेन किं भवति अथवा पदार्थस्य अनुष्ठानेन यागादीनाम् अनुष्ठानेन किं भवति अपूर्वं भवति यागादीनाम् अनुष्ठानम् अपूर्वं फलसिद्धिः एवमेव चलति खलु तर्हि किं पृषदाज्येन किं भवति इदानीम् अपूर्वं भवति किम् अपूर्वं भवति अपूर्वद्वयमस्ति अनुयाजापूर्वमस्ति विकृत्यपूर्वमस्ति तर्हि किम् अपूर्वं भवति इति कल्पयामः
इदानीं किं गृहे किञ्चित् खत्म हो गया बोल के सोच, है कि नहीं? दुकान जाके लाना है, 2-3 दुकान है, एक पास में है, दुकान से लाएंगे, पास में जो दूर से जाना है तो क्या है, प्रयत्न लाग गौरवम, ज़्यादा प्रयत्न करना पड़ता है. అవునా కదా? ఉప్పు ఖాళీ అయిపోయిందంటే ఇది అంగడి నుంచే తీసుకొస్తారు. దగ్గర ఉండే అంగడి నుంచి దూరం ఎందుకు వెళ్ళరు? టైం వేస్ట్, ప్రయత్నం ఎక్కువ ప్రయత్నం చేయాలి. అందుకు ఏమి 2 అపూర్వాలు ఉన్నాయి. ఏ అపూర్వం వస్తుంది అంటే కిం అపూర్వం లభ్యతే ఇత్యుక్తే కిం భవతి అనుయాజాపూర్వం లభ్యతే. अनुयाजानाम् अनुष्ठानेन यद् अपूर्वं तदेव साध्यं. किमर्थं? पार्श्वे अस्ति. अनुयाजार्थमेव पृषदाज्यम्, एतद् अपूर्वं पार्श्वे अस्ति. तर्हि अनुयाजापूर्वार्थमेव पृषदाज्यानाम् अनुष्ठानं. केवलम् अनुयाजस्य स्वरूपार्थं नास्ति, अपि तु अपूर्वसाधनीभूत अनुयाजार्थं. पूर्वं प्रति साधनम् अनुयाजः, तादृश अनुयाजोद्देशेन पृषदाज्यस्य तदेव उच्यते. सर्वत्र एवमेव स्वीकृतं औदुम्बरत्वम् आदिरत्वं तद् जुहोति. सर्वत्र किमस्ति? दधि विना तेन द्रव्येण यागस्य अनुष्ठानं पूर्वसाधनी अपि एवं. प्राकृत किमस्ति वाक्यं? तत्स्वरूपे अनर्थक्य प्राप्तौ तैः न विकृत्य पूर्वं लक्षयितुं किमपि अपूर्वं लक्षणीयं, नो चेत् वैयर्थ्यं भवति. किम् अपूर्वम्? अनुयाजापूर्वं लक्षणीयं. तद् अग्रे गत्वा विकृत्य पूर्वं न लक्षयितुं युक्तं. किमर्थं? विप्रकर्षा दूरे अस्ति, सन्निकृष्टमस्ति. किन्तु किमस्ति? दीक्षणीया वाङ्नियमन्यायेन स्वापूर्वमेव लक्षयितुं युक्तं सन्निकर्ष. एकः दृष्टान्तः दीयते. सोमयागे दीक्षिणी इष्टि काचित् भवति. यदा यजमानः दीक्षित तादृश किम् अनु दीक्षिणीयष्टिः इति. तत्र किमस्ति? कामस्वरः कश्चन. यावत्या वाचा कामयित तावत्या दीक्षणीयायाम् अनुब्रूयात् इति वाक्येन. कामस्वरस्य फलं किम्? किम् अदृष्टम् इत्युक्ते तत्र अपूर्वद्वयमस्ति. सोमयागस्य अङ्गं भवति दीक्षणीयष्टि. सोमयागस्य अङ्गं दीक्षणीया. तर्हि दीक्षणीयातः अपि एकम् अपूर्वम्. अनन्तरं ज्योतिष्ठोमेनापि एकम् अपूर्वं सिद्ध्यति. कामस्वरः अस्ति. कामस्वरस्य किम् अपूर्वम्? अपूर्वद्वयमस्ति. ज्योतिष्ठोमस्य एकम् अपूर्वम्, अनन्तरं तत्पूर्वं दीक्षणीयापूर्वं खलु. तर्हि किम् अपूर्वं कल्प्यते साध्यमिति? दीक्षणीयापूर्वं पार्श्वे अस्ति. तर्हि दीक्षणीयापूर्वमेव तदेव चित्रे अस्ति खलु. कामेश्वरः दीक्षणीयापूर्वम्, अनन्तरं सोमापूर्वं, यागापूर्वं. तर्हि किम् अपूर्वं कल्प्यते? वाङ्नियमस्य दीक्षणीयापूर्वमेव साध्यं. तदर्थं पार्श्वे अस्ति. एवं दृष्टान्तः दत्तः. राज्यस्य उद्देश्यं किम् इत्युक्ते अपूर्वसाधनीभूत अनुयाजः. यथा कामस्वरस्य साध्यं किम्? अपूर्वसाधनीभूता दीक्षिणी साध्यं. तद्वदेव एवं प्रकृतेपि साध्यं किम्? प्रकृते साध्यं किम्? उदाहरणे दर्शितं. ते किम्? केवलम् अनुयाजो नास्ति, पूर्वसाधनीभूत अनुयाजः. अपूर्वं प्रति साधनं भवति अनुयाजः. तादृश अनुयाजोद्देशेन तदाज्यस्य केवलम् अनुयाजोद्देशेन धनं नास्ति, पूर्वसाधनीभूत अनुयाजोद्देशेन. तदेव उच्यते दीक्षणीया वाङ्नियमन्यायेन
स्वापूर्वमेव लक्षयितुं युक्तं सन्निकर्षा। त्वं नाम स्वापूर्वं, त्वं नाम किं स्वीकर्तव्यं, दीक्षणीया स्वीकर्तव्या, दीक्षणीया पूर्वमेव। अत एव उत्पवनादीनां प्रोक्षणादि अपूर्व प्रयुक्तत्वम् उक्तं नवमे। अन्यदुदाहरणं द्वितीयं दीयते। किं? प्रोक्षणपात्रं भवति, पात्रे जलं भवति, जलस्य संस्कारः कर्तव्यः। संस्कारः किम् आकारकः? उत्पवनम् इति। उत्पवनम् एवं दर्भकुशं स्वीकृत्य एवं क्रियते खलु अर्थकर्मणि, एवं श्रौतकर्मणि क्रियते। जलस्य संस्कारः उत्पवनम् इति जलमुद्दिश्य संस्कारः क्रियते। उत्पवनमिति यः संस्कारः तस्य फलं किम् इति चिन्तयति। फलं किम्? अपूर्वद्वयमस्ति। प्रोक्षणजन्यम् अपूर्वमेकं, प्रधानस्य अपूर्वमेकं। किम् अपूर्वं पार्श्वे अस्ति? प्रोक्षणजन्यम् अपूर्वं, अतः तदेव। एवं द्वितीयम् उदाहरणं दत्तं, सुलभम् अस्ति। तदेव उच्यते। किमस्ति वाक्यम्? उत्पवनादीनां प्रोक्षणादि अपूर्वप्रयुक्तत्वम्। प्रोक्षणजन्य अपूर्वं प्रयोजकं, प्रयुक्तत्वं युक्तिः। चतुर्थाध्याये प्रयुक्तिः इति। प्रयुक्तिर्नाम प्रयोज्य प्रयोजकः। कः प्रयोजकः? किं प्रयोजकः? अत्र किम्? उत्पवनं प्रयोज्यं। प्रयोजकः कः? प्रोक्षणजन्यम् अपूर्वं राज्यं प्रयोज्यं। प्रयोजकं राजापूर्वम्। एवम् अतः विधीयमानस्य पृषदाज्यस्य वाक्यप्रतिपन्नेन अनुयाजापूर्वेण वाक्यप्रतिपन्नेन नाम वाक्यप्रमाणम् इति साधुचरणानां पक्षः खलु। विधीयमानस्य पृषदाज्यस्य अनुयाजोद्देशेन अपूर्वसाधनीभूत अनुयाजोद्देशेन पृषदाज्यं विहितं। तत् किं? वाक्येन ज्ञातं खलु, वाक्यप्रमाणेन ज्ञातं। वाक्यं नाम किं? समभिव्याहारो वाक्यं। व्याहारः नाम किं? साध्यत्वादिवाचक द्वितीयादिकं न स्यात्, द्वितीयाविभक्तिः इत्यादिकं न स्यात्। प्रकृतवाक्ये किमस्ति? पृषदाज्येन अनुयाजान् यजति। किमस्ति? क्या अस्ति? साध्यं, साधनमपि अस्ति। वाक्यप्रतिपन्नेन इति ग्रन्थे अस्ति। वाक्यप्रमाणं ज्ञातं भवति कथम् इति आगच्छति। वाक्यप्रमाणं ज्ञातं, द्वितीयादिकं न स्यात् इत्युक्तं। तद् द्वितीयादिकम् अस्ति, द्वितीयापि अस्ति, तृतीयापि अस्ति। द्वितीया अस्ति चेत् द्वितीयाश्रुतिः, द्वितीया अस्ति चेत् द्वितीया। तर्हि अङ्गत्वमपि ज्ञातं, अङ्गित्वमपि ज्ञातं खलु। द्वितीया अस्ति चेत् किम्? अङ्गं भवति वा अङ्गी भवति वा? द्वितीया अस्ति चेत् अङ्गी भवति। अनुयाजान् द्वितीया अस्ति। तर्हि एतद्विषये चिन्तयन्तु, पीपीटी अपि कुर्वन्तु। परश्वः किञ्चित् आरम्भात् एतावत्पर्यन्तं यत् अधीतमस्ति एकं कार्यशाला अस्ति खलु, कार्यं स्यात् खलु। एवं विधीयमानस्य पृषदाज्यस्य वाक्यप्रतिपन्नेन अनुयाजापूर्वेण एव निराकाङ्क्षा। तर्हि अनुयाजापूर्वं साध्यं। साधनं किं? पृषदाज्यम्। एवम् अनुयाजापूर्वेण नैराकाङ्क्षा न प्रकरणात् विकृत्यपूर्वार्थत्वं। विकृत्यपूर्वं प्रति न गन्तव्यं, दूरे अस्ति। अनुयाजापूर्वं साध्यं, अनन्तरं पृषदाज्यं साधनं खलु। प्रमाणं किं? वाक्यं खलु। अनन्तरं वयं तु अङ्गीकृत्यापि विकृत्यर्थत्वं ब्रूमः। येभिः किमुक्तं? साधुचरणैः
विकृतिं प्रति अङ्गं नास्ति इत्युक्तं खलु। परन्तु अनुयाजापूर्वार्थम् इत्युक्तम्। अनुयाजापूर्वार्थं कस्य विनियोगः? पृषदाज्यस्य विनियोगः। पृषदाज्यस्य साध्यम् अनुयाजापूर्वम् इत्युक्तम्। येभिः किं क्रियते? एतत् तातचरणानां पक्षः। येभिः किमुच्यते? निराकरणं क्रियते। वयं तु अङ्गीकृत्यापि ब्रूमः। पूर्वं गम्यताम् एकवारं। पूर्वम् इतोपि पूर्वम् इतोपि इतोपि अत्र पक्षत्रयम् आगतम्। केचित् काराणां केचित् आचार्याः इत्युक्तम्। आचार्याणां पक्षः आगतः, अनन्तरं तातचरणानां पक्षः आगतः, अनन्तरं ग्रन्थकाराणां पक्षः। आपदेवस्य कः पक्षः? वयं तु अङ्गीकृत्यापि विकृत्यर्थत्वं, नाम कृष्ये अस्ति चेदपि दूरे अस्ति चेदपि वयं किं कुर्मः? विकृत्य पूर्वं प्रति अङ्गम् इति वयं वदामः, कथञ्चित् वदामः। ज्ञायते वा? अग्रे दुष्टजनाः कदाचित् सन्तोषः कर्तव्यः। संशय अङ्गीकुर्मः। तद्वत् किम् अङ्गीकृतं? विकृत्य पूर्वमपि अङ्गीकुर्मः ते अस्ति चेदपि। तथापि बहुत्वा विकृत्यर्थत्वं पृषदाज्यस्य। विकृत्य पूर्वं प्रति गच्छामः। एतावत्पर्यन्तं नियाजापूर्वार्थम् इति पृषदाज्यस्य। तथापि न प्रकरणं विनियोजकं। प्रकरणप्रमाणं येभिः किमुक्तं? प्रकरणं नास्ति इत्यपि। विकृत्य पूर्वम् अङ्गीकुर्मः, विकृतिं प्रति अङ्गम् इति परन्तु प्रकरणं प्रमाणम्। अवगतं वा? केचित् आचार्याः किम् उक्तवन्तः? प्रकरणं प्रमाणमपि भवति, विकृतिं प्रति येभिः किम् उक्तं? विकृतिं प्रति अङ्गम् इति अंशं स्वीकुर्मः। अंशद्वयमस्ति, प्रकरणप्रमाणम् अनन्तरं विकृतिं प्रति अङ्गम्। येभिः किम् उक्तं? विकृतिं प्रति अङ्गम् इति कदाचित् कथं कुर्मः, परन्तु प्रकरणं प्रमाणम्। अतः प्रकरणस्य उदाहरणम् इति दत्तं। यथा तुम्बरो यूपो भवति, प्रकरणस्य उदाहरणम् इति दत्तं खलु। तद्वदेव पृषदाज्येन अनुयाजान् यजति अपि प्रकरणस्य उदाहरणम् इति केचन आचार्याः दत्तवन्तः। तस्य निराकरणं येभिः क्रियते। अत्र प्रकरणं द्रष्टुं समानता अस्ति खलु। खादिरो यूपो भवति, औदुम्बरो यूपो भवति इवत्। पृषदाज्येन अनुयाजान् यजति, एकः गुणः, अनन्तरं कस्य अनुष्ठानम् इति विचारः। उभयत्र समानता अस्ति, परन्तु अत्र प्रकरणं नास्ति। किमर्थम्? अग्रे पश्यामः। तथापि न प्रकरणं विनियोजकं भवति। यूपपृष्ठभावेन हि यावत् खादिरत्वम् आयाति तावत् औदुम्बरत्वविधानात् उभयाकाङ्क्षा सम्भवात् युक्तः प्रकरणविनियोगः। प्रकरणप्रमाणेन विनियोगः जातः। कुत्र? औदुम्बरो यूपो भवति। पूर्वं यः विषयः उक्तः स एव उक्तः। यूपपृष्ठभावेन प्रकृतितः विकृतिं प्रति यूपपृष्ठभावेन किमागतं? खादिरत्वं यावत् आयाति, खादिरत्वम् आगतं खलु, ब्रह्मात् आगतम् इति आयाति तावत् औदुम्बरत्वविधानात्। विकृतौ किं कृतम्? औदुम्बरत्वस्य विधानं कृतम्। उभयाकाङ्क्षा सम्भवा, उभयत्र आकाङ्क्षा अस्ति इत्यतः युक्तः प्रकरणविनियोगः, प्रकरणप्रमाणेन विनियोगो सम्भवति। एवं यावत् अनुयाजपृष्ठभावेन आज्यमायाति तावदेव यदि पृषदाज्यं विधीयते तदा उभयाकाङ्क्षा सम्भवात् प्रकरणविनियोगः भवेत्। भवति इति नास्ति, भवेत्। कदा भवेत्? यावत् अनुयाजपृष्ठभावेन, अनुयाजाः प्रकृतितः विकृतिं प्रति आगताः खलु। अनन्तरम् आज्यं यावत् आयाति, आज्यमागतं प्रकृतितः, प्रकृतौ आज्यमासीत्, केवलम् आज्यं, विकृतिं प्रति आज्यमागतम् आयाति तावदेव यदि पृषदाज्यं विधीयते। पूर्वं किमागतं? खादिरत्वमागतम्, औदुम्बरत्वस्य विधानं कृतम्। एवमेव आज्यं यदागतं तदा पृषदाज्यं विधीयते चेत् तदा एव किं भवति? उभयाकाङ्क्षा भवति। विद्यमानस्य पृषदाज्यस्यापि आकाङ्क्षा। एवं मम द्रव्यं किम् इति तस्मिन् पक्षे आकाङ्क्षा, यत्र आकाङ्क्षा अस्ति इत्यतः प्रकरणं भवति स्म, परन्तु अत्र प्रकरणं न भवति। किमर्थं?
न तु एतदस्ति न हि पृषदाज्यं नाम द्रव्यान्तरं किञ्चित् पूर्वं खादिरत्वस्य अपेक्षया औदुम्बरत्वं भिन्नमासीत् खदिरवृक्षाः अन्यः उदुम्बरवृक्षाः अन्यः परन्तु अत्र किम् आज्यापेक्षया पृषदाज्यं भिन्नम् न हि पृषदाज्यं नाम द्रव्यान्तरं यद् द्रव्यं द्रव्यान्तरं द्रव्यान्तरं किञ्चित् अन्यद् द्रव्यमेव नास्ति यत् पूर्वतनम् आज्यं तदेव आज्यम् यत् आज्यस्थानापन्नं विधीये पूर्वं किं कृतं खादिरस्थानापन्नम् औदुम्बरत्वम् आगतं पूर्वम् अत्र तु आज्यस्थानापन्नं पृषदाज्यं नास्ति तर्हि औदुम्बरत्वमिव खादिरत्वस्थानापन्नं खलु औदुम्बरत्वं किं स्थानापन्नं खादिरत्वस्थानापन्नम् एवम् आज्यस्थानापन्नं पृषदाज्यं नास्ति यतोहि आज्यापेक्षया पृषदाज्यं भिन्नं तर्हि पृषशब्दस्य पृषन्मणिः इतोपि अग्रे इतोपि एतत् पृषदाज्यं नाम किं तर्हि दधिमिश्रितम् आज्यं तदेव प्रकृतौ यद् आज्यमासीत् तदेव आज्यं विकृतौ अपि भवति परन्तु किमाज्यम् इत्युक्ते यत् विशेषणसहितं विशेषणं किं दधि तदेव उक्तं पृषशब्दस्य पृषन्मणि पृषन्मणिः इति लोके प्रयोगो पृषन्मणिः नाम किम् इत्युक्ते चित्रमणि तर्हि पृषशब्दस्य चित्रतार्थः इत्यादौ चित्रतावाचित्वेन दृष्टत्वा पृषन्ताबोधकत्वं दृष्टम् अत्रापि पृषदाज्यं नाम चित्रमाज्यं पृषन्मणि तर्हि पृषदाज्यं नाम चित्राज्यं चित्रं नाम विचित्रम् तर्हि पृषदाज्यस्य चित्राज्यवाचित्वा पृषदाज्यं नाम चित्राज्यम् अतः एव निगमेषु आज्यपान् इत्येव वक्तव्यं न तु पृषदाज्यपान् इति प्रकृतौ किमस्ति प्रकृतौ द्रव्यं किम् आज्यं केवलम् आज्यम् आज्यस्य भोक्तारः के आज्यं के पिबन्ति देवाः पिबन्ति खलु अतः आज्यपान् इति मन्त्रस्य प्रकृतौ आज्यपान् वयं सर्वे जलपान् पान् किमुक्ति वेदे प्रकृतौ आज्यपान् इत्यस्ति आज्यापेक्षया पृषदाज्यं भिन्नं चेत् किं वक्तव्यमासीत् पृषदाज्यपान् इति वक्तव्यमासीत् विकृतौ किमर्थं प्रकृतौ द्रव्यमस्ति आज्यं विकृतौ द्रव्यमस्ति पृषदाज्यं प्रकृतौ मन्त्रः अस्ति आज्यपान् आज्यपान् आवाह आज्यपान् आवाह परन्तु विकृतौ किं वक्तव्यमासीत् भिन्नं चेत् द्रव्यं पृषदाज्यपान् आवाह इति वक्तव्यमासीत् परन्तु कः मन्त्रः प्रयुज्यते इत्युक्ते आज्यपान् आवाह इत्येव द्रव्यभेदो भवति देवताभेदो भवति तदा मन्त्रोऽपि भिन्नो भवति कुत्र दृष्टम् अग्नये जुष्टं निर्वपामि इति मन्त्रः अस्ति प्रकृतौ एतत् श्रुतं वा अग्नये जुष्टं निर्वपामि प्रकृतौ प्रकृतिः आग्नेययागः आग्नेययागे देवता अस्ति अग्निः अग्निमुद्दिश्य मन्त्रः अस्ति अग्नये जुष्टं निर्वपामि विकृतौ देवता अस्ति सूर्यः सौर्ययागः विकृति आग्नेययागः प्रकृति विकृतौ सौर्ययागे देवता भवति सूर्यः तर्हि कः मन्त्रः वक्तव्यः प्रकृतिं प्रति मन्त्रः सः अतिदिष्टः अग्नये जुष्टं निरोपामि स एव मन्त्रः अतिदिष्टः अग्नये जुष्टं निरोपामि परन्तु अग्निदेवता नास्ति सूर्यदेवता अस्ति खलु तदा ऊहः कृतः कथम् ऊहः अग्निपदस्थाने सूर्यपदस्य निक्षेपः कृतः किमर्थं मन्त्रेण किं कर्तव्यं प्रकृतसम्बद्धं प्रकाशनीयं तौ अग्निः नास्ति अग्नेः प्रकाशनेन वैयर्थ्यं भवति सूर्यः प्रकाशनीयः तो सूर्यः देवता तर्हि कथं कर्तव्यं मन्त्रस्य परिवर्तनं कर्तव्यम् ऊहः इति नाम तर्हि किम् अग्नेये जुष्टं निरूपामि इति मन्त्रः कथमुच्यते सूर्याय जुष्टं निरूपामि खलु तद्वदेव अत्रापि किं कर्तव्यं पूर्वं प्रकृतौ आज्यमासीत्
विकृतौ प्रषदाज्यम् आज्यापेक्षा यदि पृथक् भवति प्रषदाज्यं तर्हि प्रषदाज्यपान् इति वक्तव्यम् ऊहा कर्तव्या आसीत् परन्तु न क्रियते आज्यपान् इत्येव मन्त्रः तर्हि किम् आगतं तेन यदा मन्त्रभेदो नास्ति तर्हि किं द्रव्यभेदोऽपि नास्ति यतः देवताभेदे सति किं मन्त्रभेदः कृतः अत्र मन्त्रभेदो नास्ति मन्त्रभेदो नास्ति नाम आगतं द्रव्यं भिन्नं पूर्वं यदा आज्यमासीत् तदेव आज्यं विकृतौ अपि अस्ति खलु ते वदति अत एव निगमेषु निगमः नाम देवता आवाहनार्थं निगमः निगमेषु आज्यपान् इत्येव वक्तव्यं न तु तदाज्यपान् तर्हि मन्त्रभेदो नास्ति इत्यतः द्रव्यभेदो नास्ति नाम प्रकृतौ यद् द्रव्यमास्ति तदेव द्रव्यं विकृतं प्रकृतौ औदुम्बरीयूपो भवति इति किं तत्र द्रव्यं भिन्नं खदिरवृक्षः आसीत् वृक्षः आगतः द्रव्यं भिन्नं जातं अत्र तु द्रव्यभेदो नास्ति अतः प्रकरणं नास्ति इत्यत्र प्रमाणं दर्शयति न च यावत् प्राकृतम् आज्यमायाति तावदेव चित्राज्यविधानात् प्रकरणविनियोगः सम्भवति इति वाच्यम् इदानीं किं वदति प्रकृतितः आज्यमागतं खलु यावदाज्याति तावत् चित्राज्यस्य विधानं क्रियते तदाज्यं भिन्नं तत् केवलं तूष्णीम् आज्यमासीत् एतत् पृषदाज्यं चेत् किं द्रव्यं भिन्नं जातं खलु तर्हि किं प्रकरणविनियोगो भवति पृषदाज्यविषये आकाङ्क्षा तु अस्ति विकृतौ तर्हि उभय आकाङ्क्षा अस्ति प्रकरणं भवति खलु इत्युक्ते प्रकरणं न भवति न हि पृषदाज्यशब्देन चित्रता गुणविशिष्टम् आज्यं विधीयते विशिष्टविधाने गौरव विकृतौ अपि नूतनद्रव्यं न विधीयते किमर्थं पृषदाज्यशब्दे पृषदाज्यम् इति पदमस्ति परन्तु यद् आज्यं प्राप्तम् आज्योद्देशेन पृषत्वस्यापि विधानं नास्ति एवं चित्रता गुणविशिष्टम् आज्यं न विधीयते चित्रता गुणविशिष्टः विशिष्टद्रव्यमस्ति आज्यं तादृश आज्यस्यापि विधानं नास्ति किमर्थं विशिष्टविधाने गौरवं प्रकृतौ किमस्ति आज्यमस्ति यथा यूपः आगतः तद्वदेव आज्यम् आगतं चेत् आज्यमुद्दिश्य पृषत्वस्य विधाने लाघवमस्ति गिफ्ट यच्छति रेड शर्ट क्या है बोल के लाल कपड़ा दे रहा है बोल के सोचिए क्या बोलेंगे या तो श्वेतवस्त्रम् अपेक्षते सः गिफ्ट यच्छन् अस्ति सः न मास्तु इति वदामश्चेदपि सः नाङ्गीकरोति न किं वदामि अस्माकम् अपेक्षितमस्ति श्वेतवस्त्रं सः रक्तवस्त्रं यच्छन् अस्ति वयं किं वदामः रक्तवस्त्रं तु यच्छन् अस्ति सः तदपि निराकृतं सः नाङ्गीकरोति यत् रक्तवस्त्रं श्वेतवस्त्रं यच्छतु केवलं श्वेतांशमेव गुणमात्रं एवमेव आज्यस्य विधानमस्ति अतः प्रकृतौ अपि आज्यमस्ति विकृतौ अतिदिष्टं यत् प्राप्तम् आज्यं तदुद्देशेन केवलं चित्रत्वस्य विधाने लाघवमस्ति इदानीं गिफ्ट् यच्छति यदानीयतु एसि यच्छतु इति वदामश्चेत् गौरवं भवति वैसा तो नहीं करना है लेकिन यहाँ भी आज्य आ रहा है तो आज्य आ रहा है थोड़ा सा राघव ये बता रहे क्या है राज्य शब्देन चित्रता गुण विशिष्टम आज्यम न विधीयते विधाने गौरव चेत गौरव आदमी गिफ्ट समय में तो सफेद कपड़ा दे दो सही नहीं था समय में दे दो गौरव हो जाता विधान है गौरव जब कपड़ा दे रहा है उस समय में क्या है कि ये रंग नहीं है दूसरा रंग बोले
ये बता रहे हैं। किंतु प्राकृत आज्य अनुवादेन, जो आज जा रहा है, प्राकृत आज्य अनुवादेन चित्रता गुण मात्रम, सिर्फ चित्र का विधान करें, लेकिन नहीं, सिर्फ विशेषण को मिलाएंगे। ऐसे उदाहरण कहाँ देखें? लोहित उष्णीषाः ऋत्विजः प्रचर। प्रकृति में क्या है? सफेद टोपी है, सफेद टोपी यहाँ प्रचरन्ति, त्याग त्याग करना, सफेद मैंने सफेद वस्त्र बांध के क्या करेंगे? लेकिन क्या है विकृति में? क्या है? लोहित उष्णीषाः ऋत्विज। यहाँ क्या है? प्रकृति में क्या है? सफेद टोपी। उस समय में विकृति में क्या गया? लोहित उष्णीषाः ऋत्विजः प्रचर। लाल टोपी क्या करेंगे? चलना नहीं, चल गए, करंती त्याग का अनुष्ठान कर। नहीं तो क्या है? जो टोपी पहनना था क्या है? लाल रंग। लौहित्यस्य आधिक्यम कृतं, विशेषणस्य विधानं कृतं। टोपी तो टोपी है, लेकिन क्या है? कलर चेंज कर दी, लेकिन एक विशेषण ज्यादा कर दी। यहाँ भी क्या है? आज एक ही ये है, अपि आज्यमस्ति, विकृतौ अपि आज्यमस्ति, परन्तु केवलं चित्रत्वस्य विधानं कृतं। हा उष्णी लौहित्यस्य विधानं कृतं, तदेव पृषत्वस्य विधानः दत्तः। लोहित उष्णीषाः ऋत्विजः प्रचरन्ति, तदुक्तं दशमचतुर्थचरणे अध्याये चतुर्थ न शास्त्रत्वा अध्याये। प्राकृतस्य एव आज्यस्य चित्रता गुणमात्र विधानम् इति शास्त्रदीपिका ग्रन्थे उक्तं। प्राकृतस्यैव आज्यस्य तौ यदाज्यम् अतिदिष्टः विकृतिः तादृशम् आज्यम् अनुज्य चित्रता गुणमात्र विधानं, केवलं चित्र कदाचित् प्रमाणं दर्शनीयम्। अस्माभिरपि यदा युद्धं क्रियते, केवलं मया यदुक्तं अयमपि एवमेव प्रदर्शयति। शास्त्रदीपिका ग्रन्थेपि एतदेव उक्तमस्ति। मया यदुक्तं तद् समीचीनं, तो किं प्रमाणं? मदुक्तमेव प्रमाणम् इति कुत्र? शास्त्रदीपिका। शास्त्रदीपिका एवम् एवञ्च विकृतेः प्राकृतेन आज्येन क्लृप्तोपकारैः अनुयाजैः निराकाङ्क्षे पश्चात् विधीयमानस्य चित्रतागुणस्य उपहोमाद्यपूर्वाङ्गवत् न प्रकरणं विनियोग। अग्रे एवञ्च विकृतेः प्राकृतेन आज्येन क्लृप्तोपकारैः अनुयाजैः निराकाङ्क्षे, अनुयाजानाम् आकाङ्क्षा आसीत्। अनुयाजस्य द्रव्यं किं? प्रकृतौ आज्यं, कृतौ किं? देवाज्यं पृषदाज्यं स्वीकृतं। किं नाम? आज्यापेक्षया तर्हि किम्? आकाङ्क्षा शान्ता। आज्यस्य अन्वये अनुयाजानाम् आकाङ्क्षा शान्ता। द्रव्यं किम्? आकाङ्क्षा। आज्यमागतं प्रकृतितः, ते आकाङ्क्षा शान्ता। एक गिलास कुछ पीना है बोल के दूध दे दिए, पानी दे दिए, एक गिलास पीने क्या करेंगे? 2 गिलास ला लिए, दो लेके आ गए। आनीतम् पातुम् एकं पर्याप्तमासीत्। वयं किं कुर्मः? द्वयमपि एकं स्वीकुर्मः, आकाङ्क्षानुसारेण कार्यं भवति। इदानीं किं? सः आज्यम् आगतं, तर्हि आज्यस्य अन्वयनेन आकाङ्क्षा शान्ता। अतः अन्यस्य द्रव्यस्य वदति आज्येन क्लृप्तोपकारैः अनुयाजैः निराकाङ्क्षे पश्चात् विधीयमानस्य चित्रता गुणं गिलास पी, आदमी दूसरा आदमी आके लाके एक गिलास आकांक्षा नहीं, लेकिन नहीं
विधीयमानस्य चित्रतागुणस्य उपहोमादि अपूर्वाङ्गवत् कृतौ प्रधान समीपे किं भवति नूतनमङ्गं भवति तद् तावत् आगतं प्रकृतौ प्रकरणं न खलु कृतौ किमस्ति पार्श्वे नूतनमङ्गं चेत् प्रकृतेः प्रधानस्य आकाङ्क्षा नास्ति खलु प्रकृतितः यदा अङ्गमागतं तयोर्मध्ये सम्बन्धो जाता जाता अतः अङ्गविषये आकाङ्क्षा नास्ति प्रधानस्य केवलं विकृतेः आकाङ्क्षा विकृतौ अपि नूतन अङ्गस्य आकाङ्क्षा मम साध्यं किम् आकाङ्क्षा प्रधानस्य तु मम साधनं किम् आकाङ्क्षा न तर्हि अन्यतराकाङ्क्षा अस्ति होमस्थाने नाम अपूर्वाङ्गस्थाने किं क्रियाकाङ्क्षा न अत्रापि आज्यमागतं विषये आकाङ्क्षा अतः आज्यमागतं खलु आज्यविषये आकाङ्क्षा जाता तर्हि केवलं चित्तत्वस्य प्रकरणे विकृतो प्रकृतेपि तत्त्वस्य प्रकरणेन अनप्रमाणेन दृष्टान्तः दत्तः किं क्रियाकाङ्क्षा संभवात् प्रकरणविनियोग होमाद्य अपूर्वाङ्गवत् न प्रकरणं विनियोग तैः उक्तं खलु ग्रन्थकारैः मम पक्षे प्रकरणं किमर्थं यदि हि प्राकृतस्य कस्यचित् गुणस्य स्थाने चित्रतागुणः विधीयेत तदा सः गुणः यावत् आयाति तावत् विकृतेः निराकाङ्क्षाभावात् चित्रतागुणस्य च तावदेव विधानात् उभयाकाङ्क्षा संभवात् प्रकरणविनियोगः भवेत् तर्हि प्रकरणं कदा भवति यथा आगतं एवं खादिरत्वम् आगतं एवं आदिरत्वस्य विधानं यथा तदेव किम् आज्यमागतं यूपस्थाने आज्यमस्ति यथा आज्यमागतं तथा किम् आज्यमागतम् आज्यस्य किमपि विशेषणं नास्ति केवलम् आज्यमागतं खलु स्थाने आज्यमस्ति खादिरत्वस्य खलु तदेव वदति किं यदि हि प्राकृतस्य कस्यचित् गुणस्य स्थाने प्रकृतौ आज्येन साकं गुणः स्यान्नाम कश्चन गुणः स्यात् स्यादेव किं भवति चित्रतागुणः विधीये विकृतौ चित्रतायाः विधानं कृतं तत्त्वस्य पूर्वं पृषत्वस्य स्थाने प्रकृतौ अन्यः गुणः भवति चेदेव प्रकरणं भवति परन्तु प्रकृतौ किमस्ति केवलम् आज्यमस्ति आज्यस्य विकृतौ काज्यस्य विशेषणमस्ति तद् विकृतौ यद् आज्यस्य तत्स्थानापन्नं किमपि नास्ति प्रकृतौ तदेव वदति गुणः विधीयेत तदा सः गुणः यावत् आयाति तावदेव यावदायाति नाम आदिरत्वं यावत् आगतं तथा औदुम्बरदानं कृतं तद्वदेव सः गुणः यावत् आयाति तावत् विकृतेः निराकाङ्क्षा आकाङ्क्षा न शान्ता तावत्पर्यन्तं प्रकृतौ येषां पदार्थानां विधानं तेषाम् अन्वयपर्यन्तम् आकाङ्क्षा अध्ययन साकं यदि गुणस्य अन्वयपर्यन्तम् आकाङ्क्षा केवलम् आज्यस्य आकाङ्क्षायाः निवारण चित्रता गुणस्य च तावदेव विधाना प्रकृतौ किं कृतं चित्रता गुण प्रकृतौ अन्यस्य गुणस्य स्थाने विहितं चेदेव उभयाकाङ्क्षा सम्भवति उभयाकाङ्क्षा भवति इति प्रकरणविनियोगः न च तादृशः प्राकृतः गुणः प्रकृतौ आज्यस्य विशेषणत्वेन कोऽपि गुणो केवलम् आज्यं कृतवेव सगुणम् आज्यं अस्ति आज्यस्य अनुयाजानाञ्च चित्रतागुणात् प्राक् एव विधानात् तस्य तत्स्थानापन्नत्वाभावात्
आज्यस्य अनुयाजानां गुणात् प्राक् आज्यमस्ति, आज्यमेव आगतम्। तस्य विधानम् आज्यस्थाने विधानं राज्यं गुणात् प्राक् एव विधानात् आज्यं तु प्रकृतितः विकृतिं प्रति आगतम्। आज्यमागतं गुणात् चित्रता गुणस्य आज्यस्य द्रव्यं किम् अन्वयो जाता अतः इत्यतः तस्य तस्थानापन्नत्वा भावः न चः दशवादनपर्यन्तम् अलं वा घट्टे स्थापय न च आज्यपृष्ठभावेन यावत् प्राकृतं निर्गुणत्वम् आयाति तावदेव अस्य विधानात् प्रकरणसम्भवः इति वाच्यम्। पूर्वं किम् उक्तवान्? प्रकृतितः आज्यमागतं विकृतौ पृष्ठदाज्यं विहितं पृष्ठत्वस्य विधानं क्रियतां प्रकरणं भवतु इति तन्न भवति। आज्यं प्रकृतौ अपि अस्ति तदेव आज्यं विकृतिं प्रति आगतम् अनन्तरम् आज्यस्य अन्वयनेन आकाङ्क्षा शान्ता। अनन्तरं किम् उक्तम्? आज्यस्थाने पृष्ठदाज्यं विहितम् इत्युक्ते परन्तु पृषत्वस्य स्थाने प्रकृतौ किमपि कोऽपि गुणः नास्ति खलु, परन्तु निर्गुणम् आज्यं विहितं गुणरहितम् आज्यं विहितं निर्गुणः एव इदानीं गुणः इति भवति। यत् निर्गुणम् आज्यमासीत् तदेव निर्गुणमेव विशेषणं जातं खलु। सः बुद्धिमान् अस्ति ज्ञानमिदस्ति, एकः अज्ञानी अस्ति तस्य विशेषणं किम्? अज्ञानता एव विशेषणं खलु। तद्वत् निर्गुणमाज्यं यावत् प्रकृतितः आगतं निर्गुणस्थाने चित्रतायाः विधानं करोतु तथा प्रकरणं उपस्थाज्यमस्ति। कादिरत्वस्य निर्गुणता अस्ति कृतौ किं कृतं? उपस्थाने आज्यमस्ति एवं औदुम्बरत्वस्य स्थाने चित्रता अस्ति तर्हि प्रकरणं भवति खलु। यथा न च आज्यपृष्ठभावेन यावत् प्राकृतं निर्गुणत्वम् आयाति निर्गुणत्वं प्लस् आज्यत्वम् आज्यं प्लस् निर्गुण आयाति तावदेव अस्य विधानात् प्रकरणसम्भवः इति। तदर्थं निर्गुणत्वस्य अविहितत्वेन गुणाज्यम् इति विधानं न कृतम्। अविहितत्वेन पाणिकण्डूयनवत् अनङ्गत्वात् विकृतेः तदाकाङ्क्षाभावात् कृतौ आकाङ्क्षा विहितविषये तो किं गुणम् आज्यं न विहितं केवलम् आज्यं विहितं आज्यविषये प्रकृतौ अपि आकाङ्क्षा तथा पाणिकण्डूयनम् इति दृष्टान्तः दत्तः वदामि चेत् एतावत् कालपर्यन्तं तेन श्रुतम् अस्माभिः शिक्षाशास्त्री उपाध्यर्थम् अधीतं तदानीं प्रतिदिनम् अध्यापकाः आगच्छन्ति शिक्षा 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 नामका इत्येव उपपादयन्ति। अस्माभिः पृष्टं प्रतिदिनं शिक्षा शिक्षा इत्युच्यते किमपि नावगम्यते इति। अध्यापकैः उक्तं भवतां श्रोतव्यमिति शिक्षा अस्माकं पाठनीयमिति शिक्षा इति। वस्तुतः न्यायप्रकाशे प्रकरणं नैवमो भवति। इतराणि प्रमाणानि सुलभतया अवगन्तुं शक्यानि सम्यक् उपपाद्यते परन्तु एतत् नैव गच्छति। परन्तु एतत् प्रकरणमपि इमे अस्माकं सहोदराः श्रीरामवर्याः PPT प्रदर्शनेन सुष्ठु उपपादितवन्तः। इतोपि अवान्तरप्रकरणादिकं पाठनीयमस्ति तदपि सम्यक् भविष्यति। अद्य सायङ्काले कृपया आगच्छन्तु। अधुना शान्तिपाठः भवति। हरिः ओम सहना भवतु
सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति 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 हरिः छायापत्रं स्वीकुरु